श्रीगुरुभ्यो नमः। हरिः ओम्। गणानाम् त्वा गणपतिगुं हवामहे कविं कवीनामुपश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदान शृण्वन्नोतिभिश्चेदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती दीनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम् नमो भगवते रुद्राय ओम् नमस्ते रुद्रमन्यबहुतो दैशवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दैषः शिवतमा शिवम् बभूवते तनुः शिवाशरव्यायातपदया नो रुद्रमृणय या ते रुद्रशिवा तनूरघोरापापकाशिनी यानस्तनुभाषन्तमया गिरिशन्ताभिचाकशी यामिषुम् गिरिशन्तहस्ते बिभर्षस्तभे शिवाम् गिरध्रताम् कुरु माहि गुंसे पुरुषम् जगत् शिवेण वचसाद्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगत यक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्यो अयीगुश्च सर्वान् जम्भयन् सर्वाच्चयातु धान्या असौ यस्ताम्रो अरुणौदबभ्रस्व मङ्गलः ये क्षेमागुम् रुद्रा अभितो दिक्षु श्रता सहस्रसो वैशाखुम् हेडहीमहे असौ यो वसर्पधिनीलग्रीवोऽभिलोहितः ऊदैनम् गोपादृशन्नदृशन्नुदहार्यः ऊदैनम् विश्वाभूतानि स दृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानोऽहम् देभ्यो करन्नमः प्रमुञ्चतन्मनस्तमुभयोराग्नियोर्जाम् याश्रते हस्तैरवः पराथा भगवो मम अवदत्यतनुस्त्वगम् सहस्राक्षतेषु ते निशीर्य शल्याणामुखा शिवो नः सुमना भव विद्यन्तनर्कवर्धिनो विशल्यो बाणभागम् हुत अनेशन्नस्येषव आभुरश्य निषङ्गतिः याते हेतिर्मी दुष्टमहस्ते बभूवते तनुः यास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय तथाय दृष्णवे उभाभ्यामुदधे नमो बाहुभ्याम् तव धन्वने परिधे धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो येषु तिस्तभारे अस्मन्निवेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ हर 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 नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो
हरिकेशेभ्यो नमस्ताराय नमः सम्भवे समयो भवे च नमः शङ्कराय नमयस्कराय च नमः शिवाय च शिवधराय च नमः तीर्थ्याय च कोल्याय च नमः पार्याय च आर्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः षष्ट्याय च फेन्याय च नमः शिखत्याय च प्रभाख्याय च ॐ त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव मृत्योर्मुक्षीयमामृतात् सञ्च मे मयश्च मे प्रियम् च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रम् च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणम् च मे यन्ता च मे धर्ता च मे श्रेमश्च मे धृतिश्च मे विश्वम् च मे महश्च मे संविच्च मे ज्ञात्रम् च मे सोश्च मे प्रदोश्च मे वीरम् च मे लयश्च मृतम् च मे अमृतम् च मे यक्ष्मम् च मे नामयश्च मे जीवायुश्च मे दीर्घायुध्वम् च मे नमित्रम् च मे मयम् च मे शुभम् च मे शयनम् च मे शोषा च मे सुदिनम् च मे जातवेदसे सुनवाम सोममराति यतोरितः दिवेदः सनः परिषदि दुर्गानि विश्वानावेव सिन्धुम् दुरिताद्यग्ने तामग्निवर्णाम् तपसा ज्वलन्तीम् वैरोचनीम् फलेषु जुष्टाम् दुर्गाम् देवीम् शरणमहम् प्रपद्ये सरसे नमः अग्रे त्वम् वारयानुभ्यो अस्मान् स्वस्ति विरज दुर्गानि विश्वा ओश्च पृथिवी बहुलानुर्वे भवातोकायतनयाय विश्वाणि नो दुर्गः जातवेदसिन्धुन्ननावादुरितादिवर्षे अग्ने त्रिवन्मनसा गृणाणोऽस्माकम् ऋतराजितकम् सहमानमुग्रमग्निकम् हुवे ममरमात्मतस्तात् सनः परिषदे सर्गानि विश्वास्यामद्देवो दुरिताद्यग्निः रत्नोऽशिगमेभ्योऽध्वरेषु धनाच्चोधारभ्यच्चतस्ते वाञ्छाग्नेर्दर्वम् विप्रयस्वास्मभ्यम् च सोपगमाय च स्वा ओभिर्जुष्टमहिषो निषिग्वम् तवेन्द्रविष्णोरणसञ्चरे वा आकस्य विष्णुमपि सम्भसानो वैष्णवेम् लोकैवादिगन्ताम् आत्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् ॐ सहना भवतु सहनो भुनक्तु सह वीर्यम् करवावहै एकस्मिन्नामधि नमस्कारमावहै ॐ शान्ति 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 श्रीगुरुभ्यो नमः हरिः गणेश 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 नमो नमामि गणपतियो गणेश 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 नमो नमामि गणपतियो गणेश
नमामि श्री दुर्गे साई नारायणी नमामि श्री दुर्गे साई नारायणी नमामि श्री दुर्गे साई नारायणी नमामि दुर्गे साई नारायणी जगदम्बे देवी भवानी जगदम्बे देवी भवानी नमामि श्री दुर्गे साई नारायणी नमामि श्री दुर्गे साई नारायणी ओम नमो भगवते वासुदेवाय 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 ओम नमः शिवाय ओम नमो नारायणाय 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 ओम नमो भगवते वासुदेवाय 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 ओम नमः शिवाय ओम नमो नारायणाय ओम नमः शिवाय ओम नमो नारायणाय ओम नमः शिवाय ओम नमो नारायणाय ओम नमो भगवते वासुदेवाय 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 शंकरा सदाशिवा चंद्रशेखरा शंकरा सदाशिवा चंद्रशेखरा शंकरा सदाशिवा चंद्रशेखरा चंद्रशेखरा साई शंकरा शंकरा सदाशिवा चंद्रशेखरा नीलकंठ शूलधारी साई शंकरा बालनेत्र त्रिपुरारी साई शंकरा चंद्रशेखरा साई शंकरा
నీలకంఠ ఘోరధారి సాయి శంకర బాలనేత రుద్రహారి సాయి శంకర नम भजो रे नारायण वेद पारायण नारायण हरि नम भजो रे नारायण वेद पारायण नारायण हरि नम भजो रे नारायण वेद पारायण नारायण हरि नम भजो रे नारायण वेद
బాబా సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద హరే గోవింద సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద హరే గోవింద సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద హరే గోవింద గోవింద హరే గోవింద గోవింద హరే గోవింద గోవింద హరే గోవింద సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద హరే గోవింద గంభీర మారుతి గంభీర మారుతి మారుతి గంభీర మారుతి మారుతి గంభీర మారుతి మారుతి అతి ధీర మారుతి మారుతి అతి ధీర మారుతి మారుతి సంగీత మారుతి మారుతి
सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शान्ति शान्ति शान्ति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।